जयतु श्रीरामः। वयमिदानीं बद्री क्षेत्रात् प्रस्थानं कुर्मः। सप्ताहं यावत् अत्र स्थित्वा भागवतपारायणं कर्तुम् अहं मम मित्रम् आगत्य सप्ताहक्रमेण यः क्रमः अस्ति तेनैव क्रमेण अत्र पारायणं कृतम्। अत्रस्थ व्यवस्थापकाः अस्माकं प्रीत्या श्रद्धया विशेषव्यवस्थां कृतवन्तः। ततः तेषां सन्निधौ वयं सर्वदा ऋणिनः भवामः। अपरश्च विशेषतः दक्षिणभारते मठाः विद्यन्ते, किन्तु इदानीं श्रीमदुत्तरादिमठाधीशाः स्वामिपादाः ये सन्ति, विशेषतः ये कर्मानुष्ठानिनः सन्ति उत्तरभारते ये गच्छन्ति तेषां कृते व्यवस्था भाव्या इति अत्यन्तं प्रेम्णा श्रद्धया च सर्वान् अत्र व्यवस्थापकान् स्थापयित्वा ते व्यवस्थां कुर्वन्ति। इत्यतः उत्तरभारते ये व्यवस्थापकाः सन्ति तेषां कृते वयम् अत्यन्तं ऋणिनः भवामः। तथैव स्वामिपादानां कृते अनन्तानन्त शिरस्साष्टाङ्ग नमस्काराः। यतोहि केवलं ये विहारार्थं गच्छन्ति तेषां कृते सर्वत्र व्यवस्था विद्यते, किन्तु उत्तरभारते ये कर्मानुष्ठानं कुर्वन्तः ये दर्शनार्थं गच्छन्ति तेषां कृते एतादृशाः मठाः अपेक्षन्ते। इत्यतः तेषां कृते पुनश्च एकवारं साष्टाङ्गनमस्काराः व्याहरामः। जयतु बद्री विशालनाथः, जयतु भारतं, जयतु संस्कृतं, जयतु श्रीरामः।